सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। नक्षत्रेषु दृष्टिः। कश्चन बालकः, तस्य पिता सङ्गीतज्ञः। उदरपोषणाय सः नगरात् नगरं गच्छन् भवति। अतः पुत्रस्य मुखदर्शनं विरलम् एव। तस्य बालस्य माता तदीये बाल्ये एव दिवं गता। मातुः वियोगात्, पितृस्नेहस्य अभावात् च सः बालः सर्वदा खिन्नमनस्कः भवति। माता दिवङ्गता इति तु सः जानाति, किन्तु दिवङ्गताः प्रत्यागन्तुं नार्हन्ति इति न अवगम्यते तेन। यदा मातुः स्मरणं तीव्रतया बाधेत तदा सः पितामहीं पीडयति। मातरं दर्शय इति। पितामही च खाद्यादिदानेन लालनेन च तं सन्तोष्य मातुस्मरणं कथञ्चित् निवारयति। एकस्यां रात्रौ तं बालं मातुः स्मरणं तीव्रतया अबाधत। सः पितामही समीपं गत्वा अवदत्, अम्बा, मातरं दर्शय, इदानीमेव दर्शय इति। पितामही एतत् विस्मारयितुं बहुधा प्रयासम् अकरोत्। तथापि बालस्य एकमेव कथनं, मातरं दर्शय इति। अन्ते किञ्चित् क्रुद्धा पितामही तं बालं गृहाङ्गणं प्रति आनीय आकाशस्थानि असङ्ख्यानि नक्षत्राणि प्रदर्श्य एतेषु अन्यतमत्वम् आप्तवती अस्ति तव माता। त्वमेव अभिज्ञानीः। बालः आकाशमेव पश्यन् नक्षत्ररूपिणीं मातरम् अभिज्ञातुं प्रयासम् अकरोत्। एतस्मिन् दिने, तदनन्तरं दिने, तस्मादपि अनन्तरं दिने, एवं प्रतिदिनं सः रात्रौ दीर्घकालं यावत् नक्षत्रदर्शनम् अकरोत्। गच्छता कालेन नक्षत्रवीक्षणं तस्य स्वभावः जातः। प्रौढत्वं गतः सः अवगतवान् यत् असङ्ख्येषु नक्षत्रेषु मातुः अन्वेषणाय प्रयासः व्यर्थः एव। तथापि नक्षत्रवीक्षणात् सः निवृत्तः न जातः। नक्षत्रवीक्षणाय सः एकं दूरवीक्षकं सज्जीकृतवान्। नक्षत्राणां ग्रहाणां च गतेः अध्ययनम् आरब्धवान् सः। गच्छता कालेन सः प्रत्यपादयत् यत् सूर्यं परितः सर्वे ग्रहाः परिभ्रमन्ति इति। गुरुशुक्रयोः विशेषाध्ययनं कृत्वा तौ परितः स्थिताः उपग्रहाः अपि तेन अभिज्ञाताः। कालान्तरे सः श्रेष्ठः खगोलविज्ञानी इति ख्यातः जातः। तस्य नाम गेलिलियो इति। 16 शतके इटलीदेशे आसीत् सः। एवं मातुः दर्शनार्थं नक्षत्रेषु निहितदृष्टिः गेलिलियो स्वस्य निरन्तरप्रयासेन श्रेष्ठः खगोलविज्ञानी जातः।